ओम श्री परमात्मने नमः। अथ दशमोऽध्यायः विभूतियोगः। श्रीभगवानुवाच भूय एव मया महाबाहो शृणु मे परमौ वचः। यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवन्न मगर्षयः। अहमादिर्हि देवानां मगर्षीणां च सर्वशः। यो माम यो मामजं जमनादिं च वेति लोकमगेश्वरम् असम्मूढः मत्येषु सर्वपापैः प्रमुच्यते। बुद्धिर्ज्ञानमसम्मोगः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव प्रतद्विद्धाः। मगर्षयः सप्त सर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषा लोक इमाः प्रजाः एता विभूतियोगञ्च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति न च रमन्ति च। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषां येषानुकम्पार्थम् अगमज्ञानजन्तमः नाशायां यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं नित्यम् आदिदेवमजो विभुम् आहुस्त्वा मृषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतत् कृतं मन्ये यन्मौ वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तमं भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमांस्त्वौ व्याप्य तिष्ठसि। कथं विद्यामहौ योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तयोऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूय भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृत। श्रीभगवानुवाच ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ
नास्तयन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहौ विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहौ शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरि शिखरिणामहम् पुरोदशाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहौ स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः सवशमश्वानां विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां नाराणां च नराधिपम् आयुधानामहौ वज्रं धेनुनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्पः सर्पानामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणां मर्यमा चास्मि यमः संयमतामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामहं झषाणां मकरश्चास्मि स्रोतशामस्मि जाह्नवी सर्गाणामादिरन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्यानां वादः प्रवदतामहम् अक्षराणां करोस्मि द्वन्द्व सामाक्षिकस्य च अहमेवाक्षयस्कालः धाताहौ विश्वतो मुखः मृत्युः सर्वहरस्ताहम् उद्भवश्च भविष्यतां कीर्तिर्वाक्च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहस्साम तथा साम्ना गायत्री छन्दसामहं मासानामार्गशीर्षोऽहम् मासानामार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्विनावगम् जयोस्मि व्यवसायोस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः
मुनीनामप्यहौ व्यासः कवीनामुशनो कविः दण्डो दमयितामस्मि नीतिरस्मि जिगीतसाम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न ततस्ति विना यस्यात् मया भूतं चराचरम् नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष एष दूतेशतः प्रोक्तः विस्तरो मया यद्य विभूतिमत्सत्त्वं श्रीर्मद्दूर्जितमेव वा तत् तत्तदेवागच्छत्वं मम तेजोंश संभवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्यहमितौ कृष्णम् एकांशेन स्थितो जगत् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम दशमोऽध्यायः। ओम श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूप दर्शन योगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यद्वयोक्तौ वचस्तेन मोहोऽयौ विहतो मम भवाभ्ययौ हि भूतानां श्रुतौ विस्तरसो मया त्वत्तः कमलपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतत् यथा तत्त्वम् आत्मानं परमेश्वर दृष्टुमिच्छामि ते रूपम् अक्षरं पुरुषोत्तमम् मन्यसे यदि तच्छक्यं मया दृष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोतसहस्रशः ज्ञानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून् यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेश यदृष्टमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याभरधरम् दिव्यगन्धानुलेपनम्
सर्वाक्षर्यमयं देवम् अनन्तौ विश्वतो मुखं दिवि सूर्यसहस्रस्य भवेद्य भवेद्य युप युप sorry भवेद्युगपद्युता यदि यदि भा सदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जहत् कृष्णं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः हृष्टरोमो धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवदेहे सर्वांस्तथा भूतविशेषशङ्कान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वान् उग्रांश दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्कद्य दुदिमप्रमेयं त्वमक्षरं परमो वेदितव्यं त्वमस्य विश्वस्य परन्निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यान् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुतांशवक्त्रं स्वतेजसा विश्वमिदं स्वतेजसा विश्वमिदं तपन्तम् या वा पृथिव्योरिदमन्तरं हि व्याप्तं त्वैकेन दिशं च सर्वाः दृष्टाभूतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहित्वा सुरशङ्का विशन्ति केचित् भेदाः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घाः स्तुन्वन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनौ मरुतशोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीक्षन्ते त्वां विस्मितोश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुरूपादम् बहुदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितान्तताहं नभस्पृशन् धीतमनेकवर्णं व्याप्ताननन्दितविशालनेत्रं दृष्ट्वा हित्वा प्रव्यथितान्तरात्मा धृतिं न विन्दामि
शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दृष्ट्वैव कालानल सन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास आमी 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 च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तथोऽसौ तथासौ सहास्मति यैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्तुष्यन्ते उत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्त ज्वलनं पतङ्गाः विशन्ति नाशाय समुद्रवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समुद्रवेगाः लेलिह्यसे ग्रसमानः समन्तात् लोकान् समग्रान् वदनैज्ज्वलन्तिभिः तेजोभिरापूर्य जगत्समग्रं पाशस्तवोघ्रा प्रतपन्ति विष्णो आज्ञागिमेको भूतानुरूपः नमोऽस्तु ते देववरं प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानापि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृतप्रवृद्धः लोकान् समोहर्तुमिह प्रवृत्तः ऋतेऽपि त्वा न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योद्धाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समुद्रम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाक्षिन् द्रोणं च भीष्मं च जयद्रथं च कर्णन् तथान्यानपि योद्धवीरान् मया हतांस्त्वं जहि मा व्यतिष्ठाः युध्यस्वजेतासि रणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वसनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सहद्गन्धं भीतः प्रणम्ये अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृत्या जहत्प्रहृष्य यनुरज्यते च रक्षांसि भीतानि दिशो द्रिवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन
ननमेरन् महात्मन् गरीयसे निवास त्वमक्षरं सदसत्तत् परयत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निधानं वेतासि वेद्यं च परं च धाम त्वया ततो विश्वमनन्तरूपं वायुर्मोऽग्निर्वरुणः शशङ्कः प्रजापतिस्त्वः प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तात् ततः पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोति ततोऽसि सर्वः सखेति मत्वा प्रभवै यदुक्तं हे कृष्ण हे यादव ये सखेति अजानता महिमानैततेदं तवेदं मया प्रसादात् प्रणयेन वापि यच्च यच्छावहासार्थमसर्थकृतोऽसि विहारशस्यासन भोजनेषु एकोत्सवाप्यच्युत तत्समक्ष्मं तक्षामये त्वामप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुर्गरीयान् नत्वत्समो यदिकः कृतोऽन्यः लोकत्रयेऽप्य प्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीक्षमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं ऋषितोऽस्मि दृष्ट्वा भयेन च प्रियथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयो विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टुपूर्वम् न वेदयज्ञाद्यय नैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यम् अहं नृलोके दृष्टं त्वदन्येन कुरु प्रवीरे माते वियता मा च विमूढभावः
दृष्ट्वा रूपं घोरमीदृशं मीदृशं ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। संजय उवाच इत्यर्जुनौ वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः। श्रीभगवानुवाच तदुद्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अभ्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा न दानेन न तेज्यया शक्यौ एव विद्धो दृष्टुवानसि मायथा भक्त्या त्वनन्यया शक्यः अहमेवाविद्धोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप। मत्कर्म कृन्मत्परमः मद्भक्तः सङ्गवर्जितः निर्वैर सर्वभूतेषु यस्य मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। श्री अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं तन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरा पार्थ मय्यावेशितचेतसाम्। मय्येव मन आध्यस्व मयि बुद्धिं निवेशयः निवशिष्यसि मय्येव अथ ऊर्ध्वन्न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय। अभ्यासेभ्य समर्थोषि
मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानो विशिष्यते ध्याना कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखश्चमी संतुष्ट सततै योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे शुचि दक्षः उदासीनो गतौ यथः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमाः भक्तस्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम 12 अध्यायः।